एष रेडियो नेपालः सम्प्रति समाचाराः श्रूयन्ताम् प्रवाचकः उपेन्द्र दाहालः। जाजरकोट भूकम्पस्य कारणेन राष्ट्रपतिना रामचन्द्र पौडेलेन स्वस्तन दिवसतो निर्धारितं फ्रान्स इटाली जर्मनी देशानां भ्रमणं स्थगितीकृतं वर्तते। विनाशकारिणा भूकम्पेन सदृश्याः प्राकृतिक विपत्तेः समये राष्ट्राद् बहिर्गमनम् उपयुक्तं न भवतीति निष्कर्षेण राष्ट्रपतिना पौडेलेन भ्रमणं स्थगितीकृतमिति एतदीय सञ्चार परामर्शदाता किरण पोखरेलः ह्यो विज्ञप्तेर्माध्यमेन असूचयत्। भ्रमणं नेपालस्य नेपालिनां च कृते अत्यन्तं महत्वपूर्णं सदपि प्राकृतिक विपत्तेः घटनस्य समये राष्ट्राद् बहिर्गमनम् उपयुक्तं न भवतीति निष्कर्षेण राष्ट्रपतिना भ्रमणं स्थगितीकृतमिति सञ्चार परामर्शदाता पोखरेलः अज्ञापयत्। राष्ट्रपतेः पौडेलस्य भूकम्पेन प्रभावितानां जनानां अवस्थां ज्ञातुम् अद्य प्रातः भूकम्प प्रभावित क्षेत्रं प्रति प्रस्थानस्य कार्यक्रमोऽस्तीति ज्ञापितं वर्तते। सर्वकारेण जाजरकोट भूकम्पेन पीडितानां जनानां उद्धार सहायता पुनस्थापनानां कार्याणि तीव्रं सञ्चालितानि सन्ति। भूकम्पन कालतो निरन्तरं प्रभावित क्षेत्रेषु सक्रियः उपप्रधान रक्षामन्त्री पूर्णबहादुर खड्का ह्यः जाजरकोट जनपदस्य मुख्यालयेन खलङ्गास्थानेन सहितानि क्षेत्राणि प्राप्य स्थलगतं निरीक्षणं व्यददातीति एतदीय सचिवालयो ज्ञापयति। उपप्रधानमन्त्री खड्का भूकम्पस्य केन्द्रबिन्दोः बारेकोट स्थानस्य स्थानीयवासिभिः सह अवोचत् उद्धारकार्यं समाप्तम्, अतः परं सर्वकारः सम्पूर्ण शक्तिं सहायता वितरणाय पुनर्निर्माणाय च योजयति। उपप्रधानमन्त्री खड्का बारेकोट ग्रामपालिकायां 1,250 च परिवाराः गृहे आवासनस्य अवस्थायां न सन्तीति तथ्याङ्काः आत्मनाः प्राप्ताः सन्तीति चर्चयन् अगदत् प्राथमिकतया साहाय्यं वितरिष्यते। जाजरकोट जनपदस्य रामीडाँडा स्थानं केन्द्रबिन्दुं निर्माय ह्यः 0.8 रेक्टर स्केल मापनस्य परकम्पः घटितो वर्तते। अपराह्नस्य 31 कलोत्तर 4 एतत् परिमापनस्य परकम्पः घटित इति सुरक्षितस्थितं भूकम्प मापन केन्द्रं ज्ञापयति। भूकम्पस्य वेगः प्रतिवेशिषु रुकुम, सल्यान, सुर्खेत, दैलेख, डोल्पा प्रभृति जनपदेष्वपि अनुभूत इति स्थानीयवासिनो वदन्ति। परकम्पनानन्तरं भेरी नगरपालिकायां कानिचन गृहाणि भग्नानि, एको जनः आतो जात इति अस्माकं संवाददाता ज्ञापयति। भूकम्पनानन्तरमपि भूयो भूय परकम्पनानां घटनात् सचेष्टाः भवितुं सर्वान् जनान् भूकम्प मापन केन्द्रम् अनुरुणद्धि। नेकपा एकीकृत समाजवादी दलेन जाजरकोट रुकुम पश्चिम जनपदयोः भूकम्प पीडित जनानां उद्धार सहयोगयोः कृते सर्वकारस्य सहयोगकोषे 25 सहस्राणि रूप्यकाणि सहयोक्तुं निर्णीतमस्ति। दलस्य आलोकनगरवर्तिनी केन्द्रीय कार्यालये ह्यः उपविष्टेन सचिवालयोपवेशेन दलस्य नेतृ कार्यकर्तृभ्यः सहयोग वित्तं संकलय्य भूकम्प पीडितेभ्यः सहयोक्तुं निर्णीतमिति दलस्य प्रवक्ता जगन्नाथ खतिवड़ा अज्ञापयत्। प्रवक्तुः खतिवड़ाभिधस्य अनुसारेण केन्द्रीय प्रदेश सर्वकाराभ्यां मन्त्रिभिः, सांसदैः, जनप्रतिनिधिभिः प्राप्त राजनीतिक नियुक्तिभिः व्यक्तिभिश्च 15 दिनानां पारिश्रमिकं दलस्य सहयोगोपचार कोषे प्रदेयमस्ति। भूकम्प प्रभावित क्षेत्रस्य सहयोगोद्धार कार्य व्यवस्थापनाय आवश्यक सहयोगानुगमनाय च दलस्य उपमहासचिवस्य प्रकाश ज्वालाभिधस्य संयोजकत्वे उपवेशेन कार्यदलं संघटितं च वर्तते। प्रवक्ता खतिवड़ा दलस्य महाधिवेशनम् आगामिनी माघमासे विधातुं निर्णीतमिति असूचयत्। दलस्य अध्यक्षेण पूर्व प्रधानमन्त्रिणा च माधव कुमार नेपालेन सहितानां पञ्चदशानां समूह अद्य चीनदेशस्य भ्रमणे प्रस्थीयमानः स्थिति ज्ञापयन्। प्रवक्ता खतिवड़ा अनेन भ्रमणेन देशद्वयस्य वामदलयोर्मध्ये घनिष्ठ सम्बन्धस्य विकासो भविष्यतीति विश्वासम् अभिव्यनक।
कोशी प्रदेशवर्तिना नेकपा एमाले दलेन प्रदेश सर्वकारात् प्रत्यावर्तितुं परं सर्वकाराय दत्तं समर्थनं सम्प्रति यथावत् स्थापयितुं निर्णीतं वर्तते। ह्यः उपविष्टेन एमाले दलस्य कोशी प्रदेश संसदीय दलस्य उपवेशेन सर्वकारात् प्रत्यावर्तितुं निर्णीतं सदपि विश्वासस्य मतं यथावत् स्थापयितुं निर्णीतमिति प्रमुख सचेतक पदीयो रेवती रमण भण्डारी अज्ञापयत्। प्रमुख सचेतक पदीयो भण्डारी कोशी प्रदेश सर्वकारे स्वदलस्य पक्षतः नियुक्तो मन्त्री प्रत्याहुतो स्थिति च असूचयत्। अधिकार दुरुपयोगानुसन्धानायोगेन वर्षावर्तिनः भूशुल्क कार्यालयस्य तात्कालिकानां भूशुल्काधिकृतानाम् एकस्य सुसांख्याधिकृतस्य एकस्य नायब सुब्बापदीयस्य च विरुद्धे राजस्व क्षरणारोपे ह्यः विशेष न्यायालये न्यायिक प्रकरणं पञ्जीकारितं वर्तते। एतैः 11 कोटीनां 10 लक्षाणां च रूप्यकाणां भ्रष्टाचरणं विहितम् इत्यारोपे न्यायिक प्रकरणमिदं पञ्जीकारितमिति आयोगस्य सहायक प्रवक्ता देवी प्रसाद थपलिया अज्ञापयत्। वर्षावर्तिनः भूशुल्क कार्यालयस्य तात्कालिक भूशुल्काधिकृतेन हरिनारायण मिश्रेण कोटिद्वयं 9 लक्षाणि च रूप्यकाणि भ्रष्टाचरितानि इत्यतः न्यायिक प्रकरणमिदं पञ्जीकारितमिति आयोगेन ज्ञापितम् अस्ति। जाजरकोट रुकुम पश्चिम जनपदयो भूकम्पेन प्रभावोत्पादनस्य पश्चात् पर्वतीय जनपदेभ्यः नेपालगञ्ज स्थानस्य राझा विमानस्थलात् आपत्कालिको डयनानि विधीयमानानि वर्तन्ते। सेनायाः हेलिकप्टरयानैः जाजरकोट रुकुम पश्चिम जनपदाभ्यां भूकम्पेन हातानां जनानाम् उपचाराय नेपालगञ्ज स्थानम् आनयनस्य नेपालगञ्ज स्थानात् सहयोग सामग्रीणां प्रभावित क्षेत्राणि प्रति नयनस्य च कार्यं विद्यमानम् अस्तीति नेपालगञ्ज विमानस्थलेन ज्ञापितं वर्तते। अस्मिन्नेव क्रमे भारतीय वायुसेनायाः विमानेन 11 टन परिमितादपि अधिक परिमाणस्य आपत्कालिक सहयोग सामग्र्यः आनीताः सन्ति। सहयोग सामग्रीषु पटवेश्म कम्बल शयनानि स्यूतानि आवश्यक औषधानि श्वासोपश्वासनोपकरणानि च वर्तन्ते। 40 मेगावाट मित क्षमतायाः जलाशययुक्त तनहु जल विद्युदायोजनायाः मुख्य जलबन्धने सेती नदी प्रत्यावर्तितास्ति। तनहु जनपदस्य रेसिङ ग्रामपालिकायाः प्रथम वडा क्षेत्रस्य व्यास नगरपालिकायाः पञ्चम वडा क्षेत्रस्य च सीम क्षेत्रात् प्रवहमाना सेती नदी एषा मुख्य जलबन्धन निर्माण स्थलात् उपरितन तटीय क्षेत्रात् 0.923 मीटर मित दीर्घ दूर्याः भूमिगत सरणिं निर्माय प्रत्यावर्तिता वर्तते। 21अधिक-200तम ख्रीष्टवर्षे प्रारब्ध निर्माणायाः भूमिगत सरण्याः निर्माणकार्यस्य सम्प्रत्येव समाप्तेः पश्चात् नद्येषा प्रत्यावर्तितास्ति। राष्ट्रपति रामचन्द्र पौडेलः नेपालस्य कृषि पर्यटनोर्जा क्षेत्रेषु निवेशयितुम् अन्तर्राष्ट्रियान् उद्योगी व्यापारिणः आह्वयति। एशिया प्रशान्त क्षेत्रीयोद्योग वाणिज्य परिसंघस्य नेपालोद्योग वाणिज्य महासंघस्य च संयुक्तायोजनायां ह्यः काष्ठमण्डपे आयोजितं 37 एशिया प्रशान्त क्षेत्रीयोद्योग वाणिज्य परिसंघ सम्मेलनम् उद्घाटयन् राष्ट्रपतिः पौडेलः नेपाले निवेशनस्य अवसराणां वर्धनस्य निवेशनस्य सहजीकरणाय विधिनां निर्माणोपक्रमस्य च हेतोः कृषि पर्यटनोर्जा क्षेत्रेषु निवेशनाय अन्तर्राष्ट्रियान् उद्योगी व्यापारिणः एवं आह्वयत्। राष्ट्रपति पौडेलः गत शुक्रवासरे दुरापन्नस्य भूकम्पस्य कारणेन जाजरकोट रुकुम पश्चिम जनपदयोः भूतायाः विपुल जनधनानां क्षतेः घटनां प्रति मानवीय भावं प्रदर्श्य पीडित जनानां सहयोगार्थं उद्यमी व्यवसायिनः अन्वरुणत्। नेपाल पञ्चाङ्ग निर्णायक विकास समित्या अस्य वर्षस्य भातृटीकायाः शुभमुहूर्तः अस्यैव कार्तिक मासस्य 29 दिवसे बुधवासरे पूर्वाह्नस्य 1:50 कलोत्तर 10 वादने स्थिति ज्ञापितं वर्तते। इति समाचाराः।